तत्तुल्यं रामनामवरानने। प्रभुना श्रीरामचन्द्रेण आरब्धस्य अश्वमेधस्य अवलोकनार्थं जनानां सागरः इव अयोध्यायां सम्प्राप्तः आसीत्। तदानीं मुनिवेशम् आरयन्तौ कुमारौ यज्ञमण्डपं प्रविष्टौ। महर्षेः वाल्मीकेः शिष्यौ लवकुशौ तौ प्रभु श्रीरामचन्द्रस्य रामकथां श्रावितवन्तौ। तौ कुमारौ आत्मनः एव पुत्रौ इति स्वयं रामचन्द्रः अपि न जानाति स्म। स्वयं प्रभु रामचन्द्रस्य अक्षिभ्याम् अश्रूणि आगतानि एतादृशं तयोः वर्णनम्। स्वयं प्रभु श्रीरामचन्द्रस्य अक्षिभ्याम् अश्रूणि आगतानि एतादृशं तयोः वर्णनमासीत्। अनुपमा अकल्पनीया एषा रचना श्रूयते श्रीरामेण स्वयं कुशलव रामायणगीतम्। सामवेदगायनं
गायनं क्रमेण सर्गं सभास्थितस्त्रीमुनिसचिवानां सभास्थितस्त्रीमुनिसचिवानां नयनजं वहति कपोले जलं नयनजं वहति जलं कुशलव तव रामायणगीतम् तदाराघवे विहायासनं दृढमुपजुगुहे निजं तदाराघवे विहायासनं दृढमुपजुगुहे निजं शैशवं संयोगं जनकसुतानां संयोगं जनकसुतानां कोपितं जानीते न परं कुपितं जानीते न परं कुशलव रामायणगीतम् कुशलव रामायणगीतम् श्रूयते श्रीरामेण स्वयं श्रूयते श्रीरामेण स्वयं कुशलव रामायणगीतम् रामायणगीतम्